श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ चतुर्थोऽध्यायः। श्रीशुक उवाच अथ हतमुत्पत्त्यैवाभिव्यज्यमानभगवल्लक्षणं साम्योपशमवैराग्यैश्वर्यमहाविभूतिभिः अनुदिनमेधमानानुभावं प्रकृतयः प्रजा ब्राह्मणा देवताश्चावनितरसमवनाय अतितरां जगृधुः। तस्य हवा इत्थं वर्ष्मणा वरीयसा बृहच्छ्लोकेन चौजसा बलेन श्रिया यशसा वीर्यशौर्याभ्यां च पिता ऋषभ इतीदं नाम चकार। तस्य हीन्द्रस्पर्धमानो भगवान् वर्षेण ववर्ष तदवधार्य भगवान् ऋषभदेवो योगेश्वरः प्रहस्य आत्मयोगमायया स्ववर्षमजनाभं नाम अभ्यवर्षत्। नाभिस्तु यथाभिलषितं सुप्रजस्त्वमवरुध्य अतिप्रमोदभरविह्वलो गद्गदाक्षरया गिरा स्वैरं गृहीतनरलोकसधर्मं भगवन्तं पुराणपुरुषं मायाविलसितमतिः वत्सतातेति सानुरागमुपलालयन् परां निर्वृतिमुपगतः। विदितानुरागमापौरप्रकृतिजनपदो राजानाभिः आत्मजं समयसेतुरक्षायामभिषिच्य ब्राह्मणेषूपनिधाय सह मेरुदेव्या विशालायां प्रसन्ननिपुणेन तपसा समाधियोगेन नरनारायणाख्यं भगवन्तं वासुदेवमुपासीनः कालेन तन्महिमानमवाप। यस्यः पाण्डवेयश्लोको उदाहरन्ति को नु तत्कर्म राजर्षेः नाभेरन्वाचरेत् पुमाने अपत्यतामगाद्यस्य हरिशुद्धेन कर्मणा ब्रह्मण्योऽन्यः कुतो नाभेः विप्रामङ्गलपूजिताः यस्य बर्हिषि यज्ञेशं दर्शयामासुरोजसा। अथ भगवान् ऋषभदेवः स्ववर्षं कर्मक्षेत्रमनुमन्यमानः प्रदर्शितगुरुकुलवासो लब्धवरैर्गुरुभिरनुज्ञातो गृहमेधिनां धर्माननुशिक्षमानो जयन्त्यामिन्द्रदत्तायाम् उभयलक्षणं कर्मसमाम्नायां नातम् अभियुञ्जन् आत्मजान् आत्मसमानानां शतं जनयामास। येषां खलु महायोगी भरतो ज्येष्ठश्रेष्ठगुण आसीद्येनेदं वर्षं भारतमिति व्यपदिशन्ति। तमनुकुशावर्त इलावर्तो ब्रह्मावर्तो मलयः केतुर्भद्रसेन इन्द्रस्पृग् विदर्भः कीकट इति नवनवतिप्रधानाः। कविर्हरिरन्तरिक्षः प्रबुद्धः पिप्पलायनः आविर्होत्रोऽथ द्रुमिलः चमसः करभाजनः इति भागवतधर्मदर्शना नवमहाभागवताः। तेषां सुचरितं भगवन्महिमोपबृंहितं वसुदेवनारदसंवादम् उपशमायनमुपरिष्टाद्वर्णयिष्यामः। यवीयां स एकाशीतिर्जायन्ते याः पितुरादेशकरा महाशालीना महाश्रोत्रिया यज्ञशीलाः कर्मविशुद्धा ब्राह्मणा बभूवुः। भगवान् ऋषभसंज्ञ आत्मतन्त्रः स्वयं नित्यनिवृत्तानर्थपरम्परः केवलानन्दानुभव ईश्वर एव विपरीतवत्कर्माण्यारभमानः कालेनानुगतं धर्ममाचरणेनोपशिक्षयन्न तद्विदां सम उपशान्तो मैत्रः कारुणिको धर्मार्थयशः प्रजानन्दामृतावरोधेन गृहेषु लोकं नियमयत्। यद्यच्छीर्षण्याचरितं तत्तदनुवर्तते लोकः। यद्यपि स्वविदितं सकलधर्मं ब्राह्मं गुह्यं ब्राह्मणैः दर्शितमार्गेण सामादिभिरुपायैः जनतामनुशशास। द्रव्यदेशकालवयः श्रद्धऋत्विग्विविधोद्देशोपजितैः सर्वैरपि क्रतुभिर्यथोपदेशं शतकृत्व इयाज। भगवतऋषभेण परिरक्ष्यमान एतस्मिन् वर्षेण कश्चन पुरुषो वाञ्छति अविद्यमानमिवात्मनोऽन्यस्मात् कथञ्चन किमपि कर्हिचिदवेक्षते भर्तर्यनुसवनं विजृम्भितस्नेहातिशयमन्तरेण। स कदाचित् अटमानो भगवान् ऋषभो ब्रह्मावर्तगतो ब्रह्मर्षिप्रवरसभायां प्रजानां निशामयन्तीनाम् आत्मजानवहितात्मनः प्रश्चर्य प्रणयभरसुयन्त्रितानपि उपशिक्षयन्निति होवाच।
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे चतुर्थोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।